దైవశక్తికి శత్రువిజయమునకు శ్రీ మేధా దక్షిణామూర్తి అష్టోత్తర శతనామావళి రజిత స్ఫటికరజితవర్ణం మౌక్తికామక్షమామృత కళశ విద్యా ముద్ర ప్రదాయకం దదత మురగరక్షం చంద్రచూడం త్రినేత్రం విద్రుత వివిధ భూషం दक्षिणामूर्तिमीडे ॐ श्री दक्षिणामूर्ति अष्टोत्तरशतनामावली ॐकाराचलसिंहेन्द्राय नमः ॐ ॐकारोज्जानकोकिलाय नमः ॐ ॐकारनीडसुखराजे नमः ॐ ॐकारार्णवकुञ्जराय नमः ॐ ं जानये नमः ॐ नगराजनिजालयाय नमः ॐ नवमाणिक्यमालाढ्याय नमः ॐ नवचन्द्रसिखामनये नमः ॐ नन्दिताशेषमौनीन्द्राय नमः ॐ नन्दीशादिमदेशिकाय नमः ॐ लसुदासाराय नमः ॐ मोहाम्बुजसुधाकराय नमः ॐ मोहान्धकारतरनये नमः ॐ <laughs> मोहोत्पलनभोमनये नमः ॐ भक्तज्ञानाब्धिसीतांशवे नमः ॐ भक्ताज्ञानतृणानलाय भक्ता नमः वों भक्ताम्बोजसहस्रांशवे नमः वों भक्तकेकिगणागणाय नमः वों भक्तकैरवराकेन्दवे नमः वों भक्तकोटिदिवाकराय नमः वों गजाननादिसम्पूज्याय नमः वों गजचर्मोज्वलाकृतये नमः वों गङ्गाधवलदिव्याङ्गाय नमः ं गङ्गामङ्गलसज्जटाय नमः वों गगनाम्बरसंविताय नमः वों गगनामुक्तमुद्दजाय नमः ॐ वदनाब्जिताब्धश्रिये नमः ॐ वदनेन्दुस्फुरद्दिशाय वा नमः ॐ वदरानैकनिपुण्याय नमः ॐ वरवीनोज्ज्वलत्कराय नमः ं वनवाससमुल्लासाय नमः वों वनवीरैकलोलुपाय नमः वो तेजःपुञ्जगणाकाराय नमः वों तेजसामपि नमः वों विनेयानां तेजःप्रदाय नमः वों तेजोमयनिजाश्रयाय नमः ओं दमितानङ्गसङ्ग्रामाय नमः ओं दरहासजिताङ्गनाय नमः ओं दयारसुधासिन्धवे नमः ओं दरिद्रधनसेवदये नमः ओं क्षीरेन्दुस्फटिकाकाराय नमः ओं क्षीरेन्दु मकुटोज्वलाय नमः ॐ क्षीरोपहाररसिकाय नमः ॐ क्षिप्रैश्वर्यफलप्रदाय नमः ॐ नानाभरणमुग्धाङ्गाय नमः ॐ नारीसम्मोहनकृतये नमः ॐ नादब्रह्मरसास्वादिने नमः ॐ नागभूषणभूषिताय नमः ॐ मूर्तिनिन्दितकन्दर्पाय नमः मूत मूर्तामूर्तजगद्वपुषे नमः ॐ मूकाज्ञानतमो बाणवे नमः ॐ मूतिमत्कल्पपादपाय नमः ॐ तरुणादित्यसङ्काशाय नमः ॐ तन्त्रीवादनतत्पराय नमः वों, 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 वों तरुमूलैकनिलयाय तरु नमः वो तप्तजाम्बूनदप्रभाय नमः ॐ तत्त्वपुस्तकोल्लसत्पानये नमः ॐ तपनोडुपलोचनाय नमः ॐ यमसन्नुतसत्कीर्तये नमः ॐ यमसंयमसंयुताय नमः ॐ यतिरूपधराय नमः ॐ मौनिने नमः ओं विग्रहाय नमः वों मन्दारहाररुचिराय नमः वों मदनायुतसुन्दराय नमः वों मन्दस्मितलसद्वक्त्राय नमः वों मधुरादरपल्लवाय नमः वं मञ्जीरमञ्जुपादाब्जाय नमः वों मणिपट्टोल्लसत्कटये नमः ं हस्ताङ्कुरितचिन्मुद्राय नमः वों हठयोगपरोत्तमाय नमः वो हंसजप्याक्षमालाज्याय नमः वों हंसेद्राराज्यपादुकाय नमः वों मेरुश्रृङ्गतटोल्लसाय नमः वों मेघश्यामनोहराय नमः वों मेधाकुरालवालाग्र्याय नमः ॐ मेधापक्वफलद्रुमाय नमः ॐ तार्मिकान्तर्गुहाभासाय नमः ॐ धर्ममार्गप्रवर्तकाय नमः ॐ दामत्रय निजारामाय नमः ॐ धर्मोत्तममनोरथाय नमः ॐ प्रबोधादारदीपश्रिये नमः ॐ प्रकाशितजगत्त्रयाय नमः ं प्रज्ञाचन्द्रशिलाचन्द्राय नमः वं प्रज्ञामणिवराकराय नमः ॐ ज्ञान्तरान्तरभासात्मने नमः ॐ ज्ञातृजातिविडूरगाय नमः ॐ ज्ञानाय द्वैतदिव्याङ्गाय नमः ओं ज्ञातृजातिकुलागताय नमः ओं प्रसन्नपारिजात्राग्राय नमः ॐ प्रणतार्यब्धिभाधवाय नमः ॐ प्रमाणभूताय नमः ॐ भूतानं प्रमाणभूताय नमः ॐ प्रपञ्चहितकारकाय नमः ॐ यत्तत्त्वमसि संवेद्याय नमः ॐ यक्षगेयात्मवैभवाय नमः ॐ यज्ञादिदेवतामूर्तये नमः वो यजमानवपुद्धराय नमः वो छत्राधिपतिविश्वेशाय नमः वो छत्रचामरसेविताय नमः वों चन्दशास्त्रादिनिपुणाय नमः वो चलजात्यादिदूरगाय नमः वों स्वाभाविकसुखैकात्मने नमः वों स्वानुभूतरसोदये नमः ं स्वाराज्यसम्पदध्यक्षाय नमः वों स्वात्मा राममहामतये नमः वों हाटकावजटूटाय नमः वों हसोदस्तारिमण्डलाय नमः वों हालाहलोज्ज्वलगलाय नमः वों, हाला वों हारायुतमनोहराय नमः